दुर्गा पञ्चकस्तोत्रम् कर्पूरेण वरेण पावकशिखा शाखायते तेजसा वासस्तेन सुकम्पते प्रतिफलं ज्ञानं मुहुर्मोदते नेत्राह्लादकरं सुपात्रलसितं सर्वाङ्गशोभाकरं दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम् आदौ देवि ददे चतुस्तव पदे त्वं ज्योतिषा भाससे दुष्टैस्तन्मम मानसे बहुविधा श्वासा जरीजृम्भते प्रारब्धानि कृतानि यानि नितरां पापानि मे नाशय दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनं नाभो द्विः प्रददे नगे शतनये त्वद्भाबहु भ्राजते तेन प्रीतमना नमामि सुतरां याचेऽपि मे कामनां शान्तिर्भूतिततिर्विभातु सदने निःशेषसौख्यं सदा दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम् आस्येतेऽपि सुकृद्ददे द्युतितरे चन्द्राननं दीप्यते दृष्टा मे हृदये विराजते महाभक्तिर्दयासागरे नत्वा त्वच्चरणौ रणाङ्गनमनः शक्तिं सुखं कामये दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनं मातो मङ्गलसाधिके शुभतनौ ते सप्तकृत्वो ददे तस्मात् तेन मुहुर्जगद्वितकरं सञ्जायते सन्महुः त्वद्भासा विपदः प्रयान्तु दुरितं दुःखानि सर्वाणि मे दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम्